ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिर्हरिवन्तोष्टूयमानोऽप्यगुणो विभ्रुविजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते नामधातुप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र त्रयोदशः पाठः गतपाठः प्रवृत्तः। अस्मिन् त्रयोदशे पाठे सर्वादौ तावत् तत्र सत्रकक्षकष्टकृच्छ्रगहनेभ्यः कण्वचिकीर्षायामिति वक्तव्यम् इति वार्तिकमाध्यमेन ये अन्येपि शब्दाः नाम सूत्रे अनुक्ताः ये अन्येपि शब्दाः परिगणिताः सत्रादयः सूत्रे नाम तत्र कष्टायक्रमणे इति सूत्रे ये अन्ये न परिगणिताः शब्दाः तान् शब्दान् आदायापि अस्माभिः तत्र रूपाणि उक्तानि सत्रायते कक्षायते इत्यादीनि। सर्वत्र पापं चिकीर्षति इति अश्वपदविग्रहः भवति इति ग्रन्थकारेण उक्तमेव। ततः कर्मणो रोमन्थतपोभ्यां वर्तिचरोः इति सूत्रम् अस्माभिः पठितं। सूत्रस्य अर्थः दृष्टः यत् तत्र रोमन्थतपोभ्यां कर्मभ्यां क्रमेण वर्तनायां चरणे चार्थे क्यङ् इति प्रत्ययः भवति इति। रोमन्थं वर्तयति रोमन्थायते इति उदाहरणं तत्र पठितम्। तत्र वार्तिकमपि पठितं। हनुचलने इति वक्तव्यं नाम हनुचलनार्थे एव तत्र अयं क्यङ् वक्तव्यः। हनुचलनार्थपरके रोमन्थने एव। अपि च चर्वितस्य आकृष्य पुनश्चर्वणम् इत्यर्थः। नेह कीटो रोमन्थं वर्तयति। अत्र तु अस्मिन् अर्थे तु अयं प्रत्ययः न भवति। अपि च उक्तम् अपानप्रदेशान् निःसृतं द्रव्यमिह रोमन्थः तदश्नातीत्यर्थः इति कैयटः। वर्तुलं करोति इत्यर्थः इति न्यासकारहरदत्तौ इति अर्थभेदचर्चा अपि ग्रन्थकारेण कृता। तत्र हनुचलन इति वक्तव्यमिति वार्तिकं पुरस्कृत्य। ततः परस्मै नाम तपसशब्दात् परस्मैपद तपस् इति तपसशब्दात् क्यङन्ताच्च परस्मैपदप्रत्ययः एव भवतु तदर्थं वार्तिकं तत्र पठितं। तपसः परस्मैपदञ्च तपश्चरति तपस्यति इति उदाहरणं तत्र पठितम्। ततः अग्रिमं सूत्रम् अस्माभिः पठितं। बाष्पोष्मभ्यामुद्वमने इति। तत्र आभ्यां कर्मभ्यां क्यङ् स्यात् नाम बाष्पोष्मभ्यां कर्मभ्याम् उद्वमनार्थे। बाष्पम् उद्वमति बाष्पायते इति तत्र उदाहरणम् अस्माभिः पठितम्। ऊष्म उद्वमति ऊष्मायते इति च पठितम् उदाहरणान्तरम्। अत्र फेनशब्दादपि एतादृश उद्वमने क्यङ् वक्तव्यः तदर्थं वार्तिकम् उक्तं। फेनाच्चेति वाच्यम् इति फेनायते इति। ततः अग्रिमं सूत्रम् अस्माभिः पठितं पठ्यमानं च वर्तते। तत् शब्दवैरकलहाभ्रकण्वमेघेभ्यः करणे इति भवति।
सूत्रस्य अर्थः दृष्टः। एभ्यः कर्मभ्यः करोत्यर्थे क्यङ् स्यात् इति। शब्दं करोति, शब्दायते इति क्रियापदम् अत्र अस्माभिः साधितं साध्यमानं च वर्तते। शब्दाय इत्येतस्य ज्ञङन्तस्य नामधातोः लट आरभ्य लिटं यावत्, अर्थात् लटः लिटः च रूपाणि अस्माभिः उक्तानि। शब्दायते लुट आरभ्य रूपाणि अग्रे वक्तव्यानि सन्ति। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्, ताः पठामः। तपस्यतीति प्रातिपदिकात् एव अस्य ज्ञङ्-उत्पत्तेः अन्तर्वर्तिनि विभक्त्यभावात् नः केति नियमाच्च पदत्वाभावान्नरुत्वमिति भावः। अयं व्याख्यातुः पक्षः भाष्यारूढः अस्ति वा न वा इति तु द्रष्टव्यः, अथवा उद्ग्रन्थे प्रतिपादितः अस्ति वा इत्यपि द्रष्टव्यम्। एवं खलु। ततः बाष्पोष्मभ्याम् उद्गमने आभ्यां कर्मभ्यामिति कर्मणो रोमन्थतवोभ्यां वर्तिचरोः इत्यतः कर्मग्रहणमनुवर्तते इति भावः। कर्मकारकवृत्तिभ्यामित्यर्थः। फेनायते इति फेनमुद्वमतीत्यर्थः। शब्दवैरकलः अग्रे शब्दवैर करणं क्रिया तदाह करोत्यर्थे इति तत्करोति इति णिचोपवादः इति च उक्तम्। इति एतावत्पर्यन्तः विषयः अस्माभिः गते पाठे पठितः। ततः अग्रे एतावत्पर्यन्तः व्याख्याभागः गते पाठे पठितः। एतावांश्च विशेषः आहत्य गते पाठे प्रवृत्तः अभूत्। अयम् अस्मत्क्रमे त्रयोदशः पाठः नामधातुप्रकरणस्यास्य प्रवृत्तः। अधुना तावत् तिङन्ते नामधातुप्रकरणस्यास्य चतुर्दशः पाठः अस्माकं क्रमे आरब्धो भवति। तत्र आदौ तावत् शब्दाय इति शब्दं करोति इत्येतस्मिन् अर्थे शब्दाय इति नामधातोः लुटः आरभ्य अवशिष्टानि रूपाणि वदामः। तत्र लुटि शब्दायिता, शब्दायितारौ, शब्दायितारः, शब्दायितासे, शब्दायितासाथे, शब्दायिताध्वे, शब्दायिताहे, शब्दायितास्वहे, शब्दायितास्महे। लृटि शब्दायिष्यते, शब्दायिष्येते, शब्दायिष्यन्ते, शब्दायिष्यसे, शब्दायिष्येथे, शब्दायिष्यध्वे, शब्दायिष्ये, शब्दायिष्यावहे, शब्दायिष्यामहे। लोटि शब्दायतां, शब्दायेतां, शब्दायन्तां, शब्दायस्व, शब्दायेधां, शब्दायध्वं, शब्दायै, शब्दायावहै, शब्दायामहै। ततः लङि अशब्दायता, अशब्दायेताम्, अशब्दायन्ता, अशब्दायथाः, अशब्दायेथाम्, अशब्दायध्वम्, अशब्दाये, अशब्दायावहि, अशब्दायामहि। ततः विधिलिङि शब्दायेता, शब्दायेयातां, शब्दायेरन्, शब्दायेथाः, शब्दायेयाथां, शब्दायेध्वं, शब्दायेया, शब्दायेवहि, शब्दायेमहि इति विधिलिङि। अधुना आशीर्लिङि शब्दायिषीष्ट, शब्दायिषीयास्तां, शब्दायिषीरन्, शब्दायिषीष्ठाः, शब्दायिषीयास्थां, शब्दायिषीढ्वं, शब्दायिषीय, शब्दायिषीवहि, शब्दायिषीमहि। ततः लुङि अशब्दायिष्ट, अशब्दायिषाताम्, अशब्दायिषत, अशब्दायिष्ठाः, अशब्दायिषाथाम्, अशब्दायिढ्वम्, अशब्दायिषि, अशब्दायिष्वहि, अशब्दायिष्महि। ततः लृङि अशब्दायिष्यत, अशब्दायिष्येताम्, अशब्दायिष्यन्त, अशब्दायिष्यथाः, अशब्दायिष्येथाम्, अशब्दायिष्यध्वम्,
अशब्दायिष्ये अशब्दायिष्यावहि अशब्दायिष्यामहि इमानि रूपाणि अत्र भवन्ति। अग्रे उच्यते पक्षे इति मूले पङ्क्तिः पठनीया। पक्षे तत्करोति इति णिजपीष्यति इति न्यासः। तत्करोति तदा चष्टे पूर्वं पठितं खलु प्रातिपदिकात् ततः पूर्वं वार्तिकमासीत् खलु तत्र चुरादौ प्रातिपदिकात् धात्वर्थे बहुलमिष्ठवच्च ततः तत्करोति तदा चष्टे इति खलु कदाचिदित्यर्थः एवं खलु। पक्षेन मूले तत्करोति तदा चष्टे इति णिजपीष्यति इति न्यासः नाम जिनेन्द्रबुद्धिमहोदयः नाम काशिकायाः व्याख्या न्यासः इति। न्यास इति कथयति भाष्यानारूढत्वमत्र अरुचिबीजम् अरुचिबीजम् इति सर्वात्मना वक्तुं न शक्यते, यतोहि तेषामपि मतानि सन्ति। तानि मतानि स्वीकृत्य पुरतः दीक्षितः उपस्थापयति तेषां मतानि। अतः बहुत्र तादृशाः विषयाः सन्ति ये भाष्येन उक्ताः सन्ति परन्तु एतेन सादरं गृह्यन्ते केन दीक्षितेन। अतः सर्वत्र अरुचिः इति व्याख्यातारः स्वपक्षात् योजयन्ति इति मम भाति। अस्तु, क्वापि अरुचिः नास्ति इति नास्ति, बहुत्र अस्ति अपि तत्र तु साक्षादेव कथयति खलु इति प्रामादिकम् इति निर्मूलम् इति एवं रीत्या। अस्तु, तर्हि तस्मिन् पक्षे चेत् शब्दी इति अण्यन्तः नामधातुः क्षन्तव्य इति अण्यन्तः सन्नन्तः धातुः सम्पद्यते तस्य च णिचश्च इत्यनेन उभयपदित्वं भवति। अतः उभयथापि रूपाणि भवन्ति। अतः रूपाणि वदामः तत्र लटि आदौ शब्दयति शब्दयतः शब्दयन्ति शब्दयसि शब्दयत्थः शब्दयथः शब्दयामि शब्दयावः शब्दयामः। आत्मनेपदपक्षे शब्दयते शब्दयेते शब्दयन्ते शब्दयेथे शब्दयेथे शब्दयध्वे शब्दये शब्दयावहे शब्दयामहे। ततः लिटि तत्रापि क्रीडिटि शब्दयाञ्चकार शब्दयाञ्चक्रतुः शब्दयाञ्चक्रुः शब्दयाञ्चकर्थ शब्दयाञ्चक्रतुः शब्दयाञ्चक्र शब्दयाञ्चकार शब्दयाञ्चकर शब्दयाञ्चकृव शब्दयाञ्चक्रिम भुविलिटि शब्दयां बभूव शब्दयां बभूवतुः शब्दयां बभूवुः शब्दयां बभूविथ शब्दयां बभूवथुः शब्दयां बभूव शब्दयां बभूव शब्दयां बभूविव शब्दयां बभूविम। असिलिटि शब्दयामास शब्दयामासतुः शब्दयामासुः शब्दयामासिथ शब्दयामासथुः शब्दयामास शब्दयामास शब्दयामासिव शब्दयामासिम। ततः अग्रे आत्मनेपदपक्षे शब्दयाञ्चक्रे शब्दयाञ्चक्राते शब्दयाञ्चक्रिरे शब्दयाञ्चक्रिषे शब्दयाञ्चक्राथे शब्दयाञ्चक्रिड्वे शब्दयाञ्चक्रे शब्दयाञ्चक्रिवहे शब्दयाञ्चक्रिमहे। लुटि शब्दयिता शब्दयितारौ शब्दयितारः शब्दयितासि शब्दयितास्थः शब्दयितास्थः शब्दयितास्मि शब्दयितास्वः शब्दयितास्मः। आत्मनेपदपक्षे शब्दयिता शब्दयितारौ शब्दयितारः शब्दयितासे शब्दयितासाथे शब्दयिताध्वे शब्दयिताहे शब्दयितास्वहे शब्दयितास्महे। लृटि परस्मैपदपक्षे शब्दयिष्यति शब्दयिष्यतः शब्दयिष्यन्ति शब्दयिष्यसि शब्दयिष्यत्थः शब्दयिष्यथः शब्दयिष्यामि शब्दयिष्यावः शब्दयिष्यामः। आत्मनेपदपक्षे शब्दयिष्यते शब्दयिष्येते शब्दयिष्यन्ते शब्दयिष्यसे शब्दयिष्येथे शब्दयिष्यध्वे शब्दयिष्ये शब्दयिष्यावहे शब्दयिष्यामहे। लोटि परस्मैपदपक्षे शब्दयतु शब्दयतात् शब्दयतां शब्दयन्तु शब्दय शब्दयतात् शब्दयतं शब्दयत शब्दयानि शब्दयाव शब्दयाम। आत्मनेपदपक्षे शब्दयतां शब्दयेतां शब्दयन्तां शब्दयस्व शब्दयेथां शब्दयध्वं शब्दयै शब्दयावहै शब्दयामहि। ततः लङि परस्मैपदपक्षे अशब्दयत् अशब्दयताम् अशब्दयन् अशब्दयः अशब्दयतम् अशब्दयत अशब्दयम् अशब्दयाव अशब्दयाम। आत्मनेपदपक्षे अशब्दयत अशब्दयेताम् अशब्दयन्त अशब्दयथाः अशब्दयेथाम् अशब्दयध्वम् अशब्दये
अशब्दयावहि अशब्दयामहि। विधिलिङ्गे परस्मैपदपक्षे शब्दयेत् शब्दयेतां शब्दयेयुः शब्दयेः शब्दयेतं शब्दयेत शब्दयेयं शब्दयेव शब्दयेम। आत्मनेपदपक्षे शब्दयेता शब्दयेयातां शब्दयेरन् शब्दयेथाः शब्दयेयाथां शब्दयेध्वं शब्दयेय शब्दयेवहि शब्दयेमहि। आश्रितिः परस्मैपदपक्षे शब्दयात् शब्दयास्तां शब्दयासुः शब्दयाः शब्दयास्तं शब्दयास्ता शब्दयासं शब्दयास्व शब्दयास्म। आत्मनेपदपक्षे शब्दयीशीष्ट शब्दयीशीयास्तां शब्दयीशीरन् शब्दयीशीष्ठाः शब्दयीशीयास्तां शब्दयीशीध्वं शब्दयीशीय शब्दयीशीवहि शब्दयीषीमहि। समीचीनम् इति आशीलिङ्गे। इदानीं तत्र लुङि तद् निश्चितुत्सृभ्यः कर्तृजम् इत्यादिकं सर्वं स्मर्तव्यं। तत्र परस्मैपदपक्षे अशशब्दत् अशशब्दतात् नैव अशशब्दत् अशशब्दताम् अशशब्दन् अशशब्दः अशशब्दतम् अशशब्दता अशशब्दम् अशशब्दाव अशशब्दाम। ततः आत्मनेपदपक्षे अशशब्दता अशशब्देताम् अशशब्दन्त अशशब्दथाः अशशब्देथाम् अशशब्दध्वम् अशशब्दे अशशब्दावहि अशशब्दामहि। लृङि परस्मैपदपक्षे अशब्दयिष्यत् अशब्दयिष्यताम् अशब्दयिष्यन् अशब्दयिष्यः अशब्दयिष्यतम् अशब्दयिष्यत अशब्दयिष्यम् अशब्दयिष्याव अशब्दयिष्याम। आत्मनेपदपक्षे अशब्दयिष्यत अशब्दयिष्येताम् अशब्दयिष्यन्त अशब्दयिष्यथाः अशब्दयिष्येथाम् अशब्दयिष्यध्वम् अशब्दयिष्ये अशब्दयिष्यावहि अशब्दयिष्यामहि। इमानि अत्र रूपाणि भवन्ति। समीचीनम्। अग्रे वार्तिकं पठ्यते। व्याख्याता इङ्गितं करोति सुदिन दुर्दिन इति वार्तिकं कथयति। मूले वार्तिकं पठामः। सुदिन दुर्दिन नीहारेभ्यश्च व्याख्याता कथयति करोत्यर्थे क्यङ् इति शेषः। अर्थात् तत्र सुदिन दुर्दिन नीहार इति एतेभ्यः शब्देभ्यः अपि करोत्यर्थे क्यङ् भवति। परन्तु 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 ततः पूर्वम् अन्यानि अपि रूपाणि सूत्रे विद्यमानान् शब्दान् आदाय सम्भवन्ति खलु। यतोहि शब्दायते इत्येव खलु एतावता अस्माभिः तत्र पठितं वर्तते। अतः शब्दशब्दमादाय वैरादीन् शब्दान् आदाय अपि रूपाणि भवेयुः खलु। तानि न व्याख्यात्र उक्तानि न च मौले उक्तानि सूत्रे ते शब्दाः सन्ति इति कृत्वा तत्सम्बद्धानि रूपाणि अपि नूनमेव अस्माभिः वक्तव्यानि। अस्तु तर्हि वैरं करोति वैरायते इत्येतस्मिन् रूपाणि वदामः। तत्र वैरायते वैरायेते वैरायन्ते वैरायसे वैरायेथे वैरायध्वे वैराये वैरायावहे वैरायामहे। ततः लिटि वैरायाञ्चक्रे वैरायाञ्चक्राते वैरायाञ्चक्रिरे वैरायाञ्चक्रिषे वैरायाञ्चक्राथे वैरायाञ्चक्रिड्वे वैरायाञ्चक्रे वैरायाञ्चक्रिवहे वैरायाञ्चक्रिमहे। भुविलिटि वैरायां बभूव वैरायां बभूवतुः वैरायां बभूवुः वैरायां बभूविथ वैरायां बभूवथुः वैरायां बभूव वैरायां बभूव वैरायां बभूविव वैरायां बभूविम। असिलिटि वैरायामास वैरायामासतुः वैरायामासुः वैरायामासिथ वैरायामासथुः वैरायामास वैरायामास वैरायामासिव वैरायामासिम। लुटि वैरायिता वैरायितारौ वैरायितारः वैरायितासे वैरायितासाथे वैरायिताध्वे वैरायिताहे वैरायितास्वहे वैरायितास्महे। लृटि वैरायिष्यते वैरायिष्येते वैरायिष्यन्ते वैरायिष्यसे वैरायिष्येथे वैरायिष्यध्वे वैरायिष्ये वैरायिष्यावहे वैरायिष्यामहे। लोटि वैरायतां वैरायेतां वैरायन्तां वैरायस्व वैरायेथां वैरायध्वं वैराये वैरायावहे वैरायामहे वैरायै वैरायावहै वैरायामहै। लङि अवैरायत अवैरायेताम् अवैरायन्त अवैरायथाः अवैरायेथाम् अवैरायध्वम् अवैराये अवैरायावहि अवैरायामहि। विधिलिङि
वैरायेत वैरायेयातां वैरायेरन् वैरायेथाः वैरायेयाथां वैरायेध्वं वैरायेय वैरायेवहि वैरायेमहि आशीर्लिङ्गि वैरायिषीष्ट वैरायिषीयास्तां वैरायिषीरन् वैरायिषीष्ठाः वैरायिषीयास्थां वैरायिषीध्वं वैरायिषीय वैरायिषीवहि वैरायिषीमहि लुङि अवैरायिष्ट अवैरायिषाताम् अवैरायिषत अवैरायिष्ठाः अवैरायिषाथाम् अवैरायिध्वम् अवैरायिषि अवैरायिष्वहि अवैरायिष्महि लृङि अवैरायिष्यत अवैरायिष्येताम् अवैरायिष्यन्त अवैरायिष्यथाः अवैरायिष्येथाम् अवैरायिष्यध्वम् अवैरायिष्ये अवैरायिष्यावहि अवैरायिष्यामहि सम्यक् अग्रिमशब्दः अस्ति कलह इति कलहं करोति इति कलहायते सम्यक् कलहायते कलहायेते कलहायन्ते कलहायसे कलहायेथे कलहायध्वे कलहाये कलहायावहे कलहायामहे लृटि लिटि तत्र विक्रीं लिटि आदौ आम् कलहायां चक्रे कलहायां चक्राते कलहायां चक्रिरे कलहायां चक्रिषे कलहायां चक्राथे कलहायां चक्रिड्वे कलहायां चक्रे कलहायां चक्रिवहे कलहायां चक्रिमहे भुविलिटि कलहायां बभूव कलहायां बभूवतुः कलहायां बभूवुः कलहायां बभूविथ कलहायां बभूवथुः कलहायां बभूव कलहायां बभूव कलहायां बभूविव कलहायां बभूविम असिलिटि कलहायामास कलहायामासतुः कलहायामासुः कलहायामासिथ कलहायामासथुः कलहायामास कलहायामास कलहायामासिव कलहायामासिम लुटि कलहायिता कलहायितारौ कलहायितारः कलहायितासि कलहायितास्थः कलहायितास्थ कलहायितास्मि कलहायितास्वः कलहायितास्मः नैव आत्मनेपदे खलु कलहायितासे कलहायितासाथे कलहायिताद्वे कलहायिताहे कलहायितास्वहे कलहायितास्महे लृटि कलहायिष्यते कलहायिष्येते कलहायिष्यन्ते कलहायिष्यसे कलहायिष्येथे कलहायिष्यध्वे कलहायिष्ये कलहायिष्यावहे कलहायिष्यामहे लोटि कलहायतां कलहायेतां कलहायन्तां कलहायस्व कलहायेथां कलहायध्वं कलहायै कलहायावहै कलहायामहै लङि अकलहायत अकलहायेताम् अकलहायन्त अकलहायथाः अकलहायेथाम् अकलहायध्वम् अकलहाये अकलहायावहि अकलहायामहि विधिलिङि कलहायेत कलहायेयातां कलहायेरन् कलहायेथाः कलहायेयाथां कलहायेध्वं कलहायेय कलहायेवहि कलहायेमहि आशीर्लिङि कलहायिषीष्ट कलहायिषीयास्तां कलहायिषीरन् कलहायिषीष्ठाः कलहायिषीयास्थां कलहायिषीध्वं कलहायिषीय कलहायिषीवहि कलहायिषीमहि लुङि अकलहायिष्ट अकलहायिषाताम् अकलहायिषत अकलहायिष्ठाः अकलहायिषाथाम् अकलहायिध्वम् अकलहायिषि अकलहायिष्वहि अकलहायिष्महि लृङि अकलहायिष्यत अकलहायिष्येताम् अकलहायिष्यन्त अकलहायिष्यथाः अकलहायिष्येथाम् अकलहायिष्ध्वम् अकलहायिष्ये अकलहायिष्यावहि अकलहायिष्यामहि समीचीनं ततः अभ्रशब्दः अस्ति खलु अग्रे अभ्रं करोति नाम अभ्रः नाम मेघः तत् करोति इत्येतस्मिन् अर्थे तं करोति इत्येतस्मिन् अर्थे तं मेघं करोति इत्यस्मिन् अर्थे अभ्राय इति क्यङन्तः नाम धातुः भवति अत्र लटि अभ्रायते अभ्रायेते अभ्रायन्ते अभ्रायसे अभ्रायेथे अभ्रायध्वे अभ्राये अभ्रायावहे अभ्रायामहे लिटि क्रीं लिटि अभ्रायां चक्रे अभ्रायां चक्राते अभ्रायां चक्रिरे अभ्रायां चक्रिषे अभ्रायां चक्राथे अभ्रायां चक्रिड्वे अभ्रायां चक्रे अभ्रायां चक्रिवहे अभ्रायां चक्रिमहे भुविलिटि अभ्रायां बभूव अभ्रायां बभूवतुः अभ्रायां बभूवुः अभ्रायां बभूविथ अभ्रायां बभूवथुः अभ्रायां बभूव अभ्रायां बभूव अभ्रायां बभूविव अभ्रायां बभूविम असिलिटि अभ्रायामास अभ्रायामासतुः अभ्रायामासुः अभ्रायामासिथ अभ्रायामासथुः अभ्रायामास
अभ्रायामास अभ्रायामासि वा अभ्रायामासि मल्लुटि अभ्राजिता अभ्राजितारौ अभ्राजितारः अभ्राजितासे अभ्राजितासाथे अभ्राजिताद्वे अभ्राजिताहे अभ्राजितास्वहे अभ्राजितास्महे लृटि अभ्रायिष्यते अभ्रायिष्येते अभ्रायिष्यन्ते अभ्रायिष्यसे अभ्रायिष्येथे अभ्रायिष्यध्वे अभ्रायिष्ये अभ्रायिष्यावहे अभ्रायिष्यामहे लोटि अभ्रायताम् अभ्रायेताम् अभ्रायन्ताम् अभ्रायस्व अभ्रायेथाम् अभ्रायध्वम् अभ्रायै अभ्रायावहै अभ्रायामहै लङि आभ्रायत आभ्रायेताम् तदेव अत्र आडजादीनाम् आटश्चेति स्मर्तव्यम् आभ्रायत आभ्रायेताम् आभ्रायन्त आभ्रायथाः आभ्रायेथाम् आभ्रायध्वम् आभ्रायै आभ्रायावहै नैव आभ्राये आभ्रायावहि आभ्रायामहि विधिलिङि अभ्रायेत अभ्रायेयाताम् अभ्रायेरन् अभ्रायेथाः अभ्रायेयाथाम् अभ्रायेध्वम् अभ्रायेया अभ्रायेवहि अभ्रायेमहि आशिलिङि अभ्रायिषीष्ट अभ्रायिषीयास्ताम् अभ्रायिषीरन् अभ्रायिषीष्ठाः अभ्रायिषीयास्थाम् अभ्रायिषीध्वम् अभ्रायिषीया अभ्रायिषीवहि अभ्रायिषीमहि अधुना लुङि अभ्रायिष्ट अभ्रायिषाताम् अभ्रायिषत अभ्रायिष्ठाः अभ्रायिषाथाम् अभ्रायिध्वम् अभ्रायिषि अभ्रायिष्वहि अभ्रायिष्महि लृङि आभ्रायिष्यत आभ्रायिष्येताम् आभ्रायिष्यन्त आभ्रायिष्यथाः आभ्रायिष्येथाम् आभ्रायिष्यध्वम् आभ्रायिष्ये आभ्रायिष्यावहि आभ्रायिष्यामहि इमानि अत्र रूपाणि भवन्ति अग्रे कण्व इति शब्दः वर्तते कण्वं करोति शब्दस्य पापम् इत्यर्थः भवति इत्युक्तं खलु अतः कण्वं करोति इत्येतस्मिन् अर्थे क्यङि सति कण्वाय इति रूपम् अत्र भवति अतः लटि कण्वायते कण्वायेते कण्वायन्ते कण्वायसे कण्वायेथे कण्वायध्वे कण्वाये कण्वायावहे कण्वायामहे लिटि तत्रापि क्रीलिटि कण्वायाञ्चक्रे कण्वायाञ्चक्राते कण्वायाञ्चक्रिरे कण्वायाञ्चकृषे कण्वायाञ्चक्राथे कण्वायाञ्चकृध्वे कण्वायाञ्चक्रे कण्वायाञ्चकृवहे कण्वायाञ्चकृमहे भुविलिटि कण्वायां बभूव कण्वायां बभूवतुः कण्वायां बभूवुः कण्वायां बभूविथ कण्वायां बभूवथुः कण्वायां बभूव कण्वायां बभूव कण्वायां बभूविव कण्वायां बभूविम असिलिटि कण्वायामास कण्वायामासतुः कण्वायामासुः कण्वायामासिथ कण्वायामासतुः कण्वायामास कण्वायामास कण्वायामासिव कण्वायामासिम लुटि कण्वायिता कण्वायितारौ कण्वायितारः कण्वायितासे कण्वायितासाथे कण्वायिताध्वे कण्वायिताहे कण्वायितास्वहे कण्वायितास्महे लृटि कण्वायिष्यते कण्वायिष्येते कण्वायिष्यन्ते कण्वायिष्यसे कण्वायिष्येथे कण्वायिष्यध्वे कण्वायिष्ये कण्वायिष्यावहे कण्वायिष्यामहे लोटि कण्वायतां कण्वायेतां कण्वायन्तां कण्वायस्व कण्वायेथां कण्वायध्वम् कण्वायै कण्वायावहै कण्वायामहै लङि अकण्वायत अकण्वायेताम् अकण्वायन्त अकण्वायथाः अकण्वायेथाम् अकण्वायध्वम् अकण्वाये अकण्वायावहि अकण्वायामहि विधिलिङि कण्वायेत कण्वायेयातां कण्वायेरन् कण्वायेथाः कण्वायेयाथां कण्वायेध्वम् कण्वायेया कण्वायेवहि कण्वायेमहि आशिलिङि कण्वायिषीष्ट कण्वायिषीयास्तां कण्वायिषीरन् कण्वायिषीष्ठाः कण्वायिषीयास्थां कण्वायिषीध्वम् कण्वायिषीय कण्वायिषीवहि कण्वायिषीमहि लुङि अकण्वायिष्ट अकण्वायिषाताम् अकण्वायिषत अकण्वायिष्ठाः अकण्वायिषाथाम् अकण्वायिध्वम् अकण्वायिषि अकण्वायिष्वहि अकण्वायिष्महि लृङि अकण्वायिष्यत अकण्वायिष्येताम् अकण्वायिष्यन्त अकण्वायिष्यथाः अकण्वायिष्येथाम् अकण्वायिष्यध्वम् अकण्वायिष्ये अकण्वायिष्यावहि अकण्वायिष्यामहि इमानि
अत्र रूपाणि भवन्ति। अग्रे मेघशब्दः वर्तते। मेघशब्दादपि मेघं करोति इत्येतस्मिन् अर्थे क्यङि दीर्घे नाम तत्र अकृसार्वधातुकयोर्दीर्घत्वेन दीर्घे मेघाय इति क्यङन्तः नाम धातुसिद्धः भवति। अत्र लटि मेघायते मेघायेते मेघायन्ते मेघायसे मेघायेथे मेघायध्वे मेघाये मेघायावहे मेघायामहे लिटि तत्रापि क्रीलिटि मेघायाञ्चक्रे मेघायाञ्चक्राते मेघायाञ्चक्रिरे मेघायाञ्चकृषे मेघायाञ्चक्राथे मेघायाञ्चक्रिड्वे मेघायाञ्चक्रे मेघायाञ्चक्रिवहे मेघायाञ्चक्रिमहे भूलिटि मेघायां बभूव मेघायां बभूवतुः मेघायां बभूवुः मेघायां बभूविथ मेघायां बभूवथुः मेघायां बभूव मेघायां बभूव मेघायां बभूविव मेघायां बभूविम असिलिटि मेघायामास मेघायामासतुः मेघायामासुः मेघायामासिथ मेघायामासथुः मेघायामास मेघायामास मेघायामासिव मेघायामासिम लुटि मेघायिता मेघायितारौ मेघायितारः मेघायितासे मेघायितासाथे मेघायिताद्भे मेघायिताहे मेघायितास्वहे मेघायितास्महे लृटि मेघायिष्यते मेघायिष्येते मेघायिष्यन्ते मेघायिष्यसे मेघायिष्येथे मेघायिष्यध्वे मेघायिष्ये मेघायिष्यावहे मेघायिष्यामहे लोटि मेघायतां मेघायेतां मेघायन्तां मेघायस्व मेघायेथां मेघायध्वं मेघायै मेघायावहै मेघायामहै लङि अमेघायत अमेघायेताम् अमेघायन्त अमेघायथाः अमेघायेथाम् अमेघायध्वम् अमेघाये अमेघायावहि अमेघायामहि विधिलिङि मेघायेता मेघायेयातां मेघायेरन् मेघायेथाः मेघायेयाथां मेघायेध्वम् मेघायेया मेघायेवहि मेघायेमहि आशीर्लिङि मेघायिषीष्ट मेघायिषीयास्तां मेघायिषीरन् मेघायिषीष्ठाः मेघायिषीयास्थां मेघायिषीध्वम् मेघायिषीय मेघायिषीवहि मेघायिषीमहि लुङि अमेघायिष्ट अमेघायिषाताम् अमेघायिषत अमेघायिष्ठाः अमेघायिषाथाम् अमेघायिध्वम् अमेघायिषि अमेघायिष्वहि अमेघायिष्महि लृङि अमेघायिष्यत अमेघायिष्येताम् अमेघायिष्यन्त अमेघायिष्यथाः अमेघायिष्येथाम् अमेघायिष्यध्वम् अमेघायिष्ये अमेघायिष्यावहि अमेघायिष्यामहि इमानि अत्र रूपाणि भवन्ति। अग्रे तदेव वार्तिकम् अस्माभिः आरब्धमासीत् सुदिनदुर्दिननीहारेभ्यश्च इति वार्तिकं करोत्यर्थे क्यङिति शेषः इत्युच्यते। कोऽर्थः नाम तद् सुदिनदुर्दिननीहार एतेभ्यः अपि तत्र कारणार्थे नाम पूर्वसूत्रे यः अर्थः उक्तः तत् करोति इत्येतस्मिन् अर्थे नाम करोति इत्येतस्मिन् अर्थे क्यङ् इति प्रत्ययः भवति। सुदिनं करोति इति सुदिनायते इति रूपं भवति तत्र मूले प्रदत्तम्। अत्र सुदिन इति शब्दात् क्यङि सति दीर्घे च सति सुदिनाय इति रूपं भवति। तत्र लटि सुदिनायते सुदिनायेते सुदिनायन्ते सुदिनायसे सुदिनायेथे सुदिनायध्वे सुदिनाये सुदिनायावहे सुदिनायामहे लिटि तत्रापि क्रीं लिटि सुदिनायाञ्चक्रे सुदिनायाञ्चक्राते सुदिनायाञ्चक्रिरे सुदिनायाञ्चकृषे सुदिनायाञ्चक्राथे सुदिनायाञ्चक्रिड्वे सुदिनायाञ्चक्रे सुदिनायाञ्चक्रिवहे सुदिनायाञ्चक्रिमहे भूलिटि सुदिनायां बभूव सुदिनायां बभूवतुः सुदिनायां बभूवुः सुदिनायां बभूविथ सुदिनायां बभूवथुः सुदिनायां बभूव सुदिनायां बभूव सुदिनायां बभूविव सुदिनायां बभूविम असिलिटि सुदिनायामास सुदिनायामासतुः सुदिनायामासुः सुदिनायामासिथ सुदिनायामासथुः सुदिनायामास सुदिनायामास सुदिनायामासिव सुदिनायामासिम ततः लुटि सुदिनायिता सुदिनायितारौ सुदिनायितारः सुदिनायितासे सुदिनायितासाथे सुदिनायिताद्वये
सुदिनायिताहे सुदिनायितास्वहे सुदिनायितास्महे लृटि सुदिनायिष्यते सुदिनायिष्येते सुदिनायिष्यन्ते सुदिनायिष्यसे सुदिनायिष्येथे सुदिनायिष्यद्भे सुदिनायिष्ये सुदिनायिष्यावहे सुदिनायिष्यामहे लोटि सुदिनायतां सुदिनायेतां सुदिनायन्तां सुदिनायस्व सुदिनायेथां सुदिनायध्वं सुदिनायै सुदिनायावहै सुदिनायामहै लङि असुदिनायता असुदिनायेताम् असुदिनायन्त अत्र पश्यन्तु अत्र लङ्लकारः खलु एषः लङ्लकारे तदेव उपसर्गसमानाकारकं पूर्वपदं पृथक् क्रियते इति सः विशेषः अत्रापि प्रवर्तेत खलु। तथा चेत् लङि असुदिनायत इति न स्यात् स्वदिनायत इति स्यात् एवं खलु। तत्र उक्तं खलु अस्माभिः किं नाम सङ्ग्रामशब्दः तत्र पठितः खलु, परन्तु तद् भृशादिभ्यो भूव्यच्वेररूपश्च हलः आं क्यङः एव पक्षे खलु सोऽपि विशेषः अस्माभिः पठितः। तत्र युद्धे योऽयं ग्रामशब्दः इत्युक्तेऽपि सामर्थ्यशब्दात् सङ्ग्रामशब्दे लब्धे विशिष्टपाठः ज्ञापयति उपसर्गसमानाकारकं पूर्वपदं धातुन्याप्रयोजकप्रत्यये चिकीर्षते पृथक् क्रियते तत् समर्थव्यम् अवश्यम्। अतः अत्र सु एतदनन्तरं प्रत्ययः अडागमः। अतः स्वदिनायत स्वदिनायेतां स्वदिनायन्त स्वदिनायथाः स्वदिनायेथां स्वदिनायध्वं स्वदिनाये स्वदिनायावहि स्वदिनायामहि इति रूपाणि वक्तव्यानि। विधिलिङि सुदिनायेत सुदिनायेयातां सुदिनायेरन् सुदिनायेथाः सुदिनायेयाथां सुदिनायेध्वं सुदिनायेय सुदिनायेवहि सुदिनायेमहि। आशीर्लिङि सुदिनायीषीष्ट सुदिनायीषीयास्तां सुदिनायीषीरन् सुदिनायीषीष्ठाः सुदिनायीषीयास्तां सुदिनायीषीढ्वं सुदिनायीषीय सुदिनायीषीवहि सुदिनायीषीमहि। आशीर्लिङि असुदिनायिष्ट असुदिनायिषातां नैव अत्रापि तथैव खलु उपसर्गसमानाकारकं पूर्वपदं पृथक् क्रियते। अतः स्वदिनायिष्ट स्वदिनायिषातां स्वदिनायिषत स्वदिनायिष्ठाः स्वदिनायिषातां स्वदिनायिढ्वं स्वदिनायिषि स्वदिनायिष्वहि स्वदिनायिष्महि। सम्यक्। ततः लृङ्लकारेपि तथैव स्वदिनायिष्यत् स्वदिनायिष्यतां स्वदिनायिष्यन् स्वदिनायिष्यत् स्वदिनायिष्येतां पुनः वदामि स्वदिनायिष्यत स्वदिनायिष्येतां स्वदिनायिष्यन्त स्वदिनायिष्यथाः स्वदिनायिष्येथां स्वदिनायिष्यध्वं स्वदिनायिष्ये स्वदिनायिष्यावहि स्वदिनायिष्यामहि इमानि रूपाणि अत्र अवगन्तव्यानि। अग्रे तत्र दुर्दिन इति शब्दः वर्तते। तत्र दुर्दिन इति शब्दात् क्यङि सति दीर्घे च सति दुर्दिनाय इति नामधातुः सिद्धः भवति क्यान्तः। अस्य लटिरूपाणि वदामः। दुर्दिनायते अर्थः कः? दुर्दिनं करोति इति दुर्दिनायते। दुर्दिनायते दुर्दिनायेते दुर्दिनायन्ते दुर्दिनायसे दुर्दिनायेथे दुर्दिनायध्वे दुर्दिनाये दुर्दिनायावहे दुर्दिनायामहे लिटि तत्रापि क्रीनिटि दुर्दिनायाञ्चक्रे दुर्दिनायाञ्चक्राते दुर्दिनायाञ्चक्रिरे दुर्दिनायाञ्चक्रिषे दुर्दिनायाञ्चक्राथे दुर्दिनायाञ्चक्रिढ्वे दुर्दिनायाञ्चक्रे दुर्दिनायाञ्चक्रिवहे दुर्दिनायाञ्चक्रिमहे भुविलिटि दुर्दिनायां बभूव दुर्दिनायां बभूवतुः दुर्दिनायां बभूवुः दुर्दिनायां बभूविथ दुर्दिनायां बभूवथुः दुर्दिनायां बभूव दुर्दिनायां बभूव दुर्दिनायां बभूविव दुर्दिनायां बभूविम असिलिटि
दुर्दिनायामास दुर्दिनायामासतुः दुर्दिनायामासुः दुर्दिनायामासिथ दुर्दिनायामासथुः दुर्दिनायामास दुर्दिनायामास दुर्दिनायामासिव दुर्दिनायामासिम लुटि दुर्दिनायिता दुर्दिनायितारौ दुर्दिनायितारः दुर्दिनायितासे दुर्दिनायितासाथे दुर्दिनायिताद्वे दुर्दिनायिताहे दुर्दिनायितास्वहे दुर्दिनायितास्महे लृटि दुर्दिनायिष्यते दुर्दिनायिष्येते दुर्दिनायिष्यन्ते दुर्दिनायिष्यसे दुर्दिनायिष्येथे दुर्दिनायिष्यद्वे दुर्दिनायिष्ये दुर्दिनायिष्यावहे दुर्दिनायिष्यामहे लोटि दुर्दिनायतां दुर्दिनायेतां दुर्दिनायन्तां दुर्दिना यथा दुर्दिनायस्व दुर्दिनायेथां दुर्दिनायध्वं दुर्दिनायै दुर्दिनायावहै दुर्दिनायामहै लङि अत्रापि उपसर्गसमानाकारकं पूर्वपदं पृथक् कर्तव्यम् अतः दुर अदिनायत दुरदिनायत एवं खलु दुरदिनायत दुरदिनायेतां दुरदिनायन्ता दुरदिनायथाः दुरदिनायेथां दुरदिनायध्वं दुरदिनाये दुरदिनायावहि दुरदिनायामहि विधिलिङ्गि दुर्दिनायेता दुर्दिनायेयातां दुर्दिनायेरन् दुर्दिनायेथाः दुर्दिनायेयाथां दुर्दिनायेध्वं दुर्दिनायेया दुर्दिनायेवहि दुर्दिनायेमहि आशीर्लिङ्गि दुर्दिनायिषीष्ट दुर्दिनायिषीयास्तां दुर्दिनायिषीरन् दुर्दिनायिषीष्ठाः दुर्दिनायिषीयास्थां दुर्दिनायिषी पुनः वदामि दुर्दिनायिषीष्ट दुर्दिनायिषीयास्तां दुर्दिनायिषीरन् मध्यमपुरुषे दुर्दिनायिषीष्ठाः दुर्दिनायिषीयास्थां दुर्दिनायिषीध्वं दुर्दिनायिषीय दुर्दिनायिषीवहि दुर्दिनायिषीमहि ततः लुङि दुरदिनायिष्ट दुरदिनायिषातां दुरदिनायिषत दुरदिनायिष्ठाः दुरदिनायिषाथां दुरदिनायिढ्वं दुरदिनायिषि दुरदिनायिष्वहि दुरदिनायिष्महि लृङि लुङियुक्तानि खलु अधुना लृङि दुरदिनायिष्यत दुरदिनायिष्येतां दुरदिनायिष्यन्त दुरदिनायिष्यथाः दुरदिनायिष्येथां दुरदिनायिष्यध्वं दुरदिनायिष्ये दुरदिनायिष्यावहि दुरदिनायिष्यामहि इति इमानि रूपाणि भवन्ति अग्रे नीहारं करोति नीहारायते इति अपि रूपाणि अत्र ज्ञातव्यानि यतोहि नीहारशब्दः वार्तिके पठितः वर्तते अतः समीचीनम् आं तत्र वस्तुतः उपसर्गसमानाकारकं पूर्वपदं न दृश्यते वस्तुतः उपसर्गः अस्ति नि इत्येव अस्ति तस्य इकारस्य दीर्घः भवति तस्य इकारस्य ईकारः जायते अतः नीहारायते इति जायते तत्र दीर्घविधायकं सूत्रम् उपसर्गस्य घञ्यमनुष्ये बहुलम् इति अवगन्तव्यम् इति अहं चिन्तयामि अतः अत्रापि उपसर्गसमानाकारं पूर्वपदं लङि लुङि लृङि च पृथक् कर्तव्यम् इति मम मतिः अस्तु पश्यामः अत्र असङ्गतिरपि भवितुमर्हति तत्र भवन्तः सुधीयश्रोतारः परिष्करिष्यन्त्येव इति अहं विभावयामि प्रार्थये च अस्तु तर्हि क्यङि नीहाराय इति नामधातुः सिद्धः भवति अत्र लटि नीहारायते नीहारायते नीहारायन्ते नीहारायसे नीहारायेथे नीहारायध्वे नीहाराये नीहारायावहे नीहारायामहे लिटि तत्रापि क्रीलिटि नीहारायाञ्चक्रे नीहारायाञ्चक्राते नीहारायाञ्चक्रिरे नीहारायाञ्चक्रिषे नीहारायाञ्चक्राथे नीहारायाञ्चक्रिड्वे नीहारायाञ्चक्रे नीहारायाञ्चक्रिवहे नीहारायाञ्चक्रिमहे भुविलिटि नीहारायां बभूव नीहारायां बभूवतुः नीहारायां बभूवुः
नीहारायां बभूविधनीहारायां बभूवथुः नीहारायां बभूव नीहारायां बभूव नीहारायां बभूविव नीहारायां बभूविम असिलिटि नीहारायामास नीहारायामासतुः नीहारायामासुः नीहारायामासिथ नीहारायामासथुः नीहारायामास नीहारायामास नीहारायामासिव नीहारायामासिम लुटि नीहारायिता नीहारायितासे नीहारायिता नीहारायितारौ नीहारायितारः नीहारायितासे नीहारायितासाथे नीहारायिताद्वे नीहारायिताहे नीहारायितास्महे नीहारायितास्महे लृटि तत् क्षन्तव्यः तत्र अग्रे लृट् लकारः भवति नीहारायिष्यते लृटि नीहारायिष्यते नीहारायिष्येते नीहारायिष्यन्ते नीहारायिष्यसे नीहारायिष्येथे नीहारायिष्यद्वे नीहारायिष्ये नीहारायिष्यावहे नीहारायिष्यामहे लोटि नीहारायतां नीहारायेतां नीहारायन्तां नीहारायस्व नीहारायेथां नीहारायध्वं नीहारायै नीहारायावहै नीहारायामहै लङि न्यहारायत यदि उपसर्गसमानाकारं पूर्वतं पृथक् कर्तव्यं तर्हि न्यहारायत न्यहारायेतां न्यहारायन्त न्यहारायथाः न्यहारायेथां न्यहारायध्वं न्यहाराये न्यहारायावहि न्यहारायामहि विधृङि नीहारायेत नीहारायेयातां नीहारायेरन् नीहारायेथाः नीहारायेयाथां नीहारायेध्वं नीहारायेय नीहारायेवहि नीहारायेमहि ततः आशीर्लिङ्गि नीहारायिषीष्ट नीहारायिषीयास्तां नीहारायिषीरन् नीहारायिषीष्ठाः नीहारायिषीयास्तां नीहारायिषीढ्वं नीहारायिषीय नीहारायिषीवहि नीहारायिषीमहि ततः लुङि न्यहारायिष्ट न्यहारायिषातां न्यहारायिषत न्यहारायिष्ठाः न्यहारायिषाथां न्यहारायिढ्वं न्यहारायिषि न्यहारायिष्वहि न्यहारायिष्महि ततः लृङि न्यहारायिष्यत न्यहारायिष्येतां न्यहारायिष्यन्त न्यहारायिष्यथाः न्यहारायिष्येथां न्यहारायिष्यध्वं न्यहारायिष्ये न्यहारायिष्यावहि न्यहारायिष्यामहि इमानि रूपाणि अत्र भवन्ति एवञ्च सुदिनदुर्दिननीहारेभ्यश्च इति वार्तिकगतः अपि विशेषः सम्पन्नः अग्रिमं सूत्रम् अधुना अस्माभिः पठनीयं वर्तते व्याख्याता इङ्गितं करोति सुखादिभ्यः मूले पश्यामश्चेत् सुखादिभ्यः कर्तृवेदनायाम् इति भवति सूत्रम् तत्र सुख आदिः येषान्ते सुखादयः तेभ्यः सुखादिभ्यः समीचीनं ततः कर्तृवेदनायां सुखादिभ्यः इति पञ्चम्यन्तं पञ्चमीविभक्तेः बहुवचनान्तं भवति कर्तृवेदनायाम् इति सप्तम्यन्तं पदं भवति एवं खलु तत्र व्याख्याता कथयति कर्तृ इति पृथक् पदं लुप्तषष्ठीकं कर्तृवेदनायाम् इति कर्तुः वेदना कर्तृवेदना तस्यां कर्तृवेदनायाम् इति वन्नास्ति इति भावः अत्र कर्तृ इति पदं पृथगेव वर्तते इति भावः तच्च लुप्तषष्ठीकं नाम कर्तुः इति अस्ति वस्तुतः सुखादिभ्यः कर्तुर्वेदनायाम् इति अस्ति वस्तुतः परन्तु तत्र लाघवदृष्ट्या लोपः आश्रितः वर्तते न विभक्तिलुक् आश्रितः वर्तते अग्रे कथयति व्याख्याता रोमन्थतवोभ्यां वर्तिचरोः इत्यतः
कर्मणो रोमन्थतोभ्यां वृत्तिचरो इत्यतः कर्मग्रहणानुवृत्तिं मत्वा आह एभ्यः कर्मभ्यः इति। नाम सुखादिगणे पठिताः शब्दाः ये कर्मभूताः तान् कथयन् अस्ति। एभ्यः इति कृत्वा एभ्यः कर्मभ्यः नाम ते कर्मभूताः अपेक्षिताः। वेदनायाम् अर्थे क्यङ् स्यात्। वेदना कर्तुः एव चेत् सुखादीनि स्युः। वेदनायाः कर्ता यः वर्तते तस्य एव यदि सुखादीनि भवन्ति तर्हि इति भावः। एवं खलु। वेदनायामिति व्याख्याता कथयति ज्ञाने इत्यर्थः। नाम विदज्ञाने इति धातोः वेदनाशब्दः सिद्धः यः तेन ज्ञानार्थः इति स्वीकर्तव्यः इति भावः। कथयति कर्तृत्वञ्च वेदनां प्रत्येव विवक्षितम् उपस्थितत्वात्। वेदनां प्रत्येव कर्तृत्वम् अत्र विवक्षितं वर्तते। वेदनाकर्तृवृत्तिभ्यः अथवा वेदनाकर्तृवाचकेभ्यः सुखादिशब्देभ्यः इति लभ्यते इति कथयति व्याख्याता। फलितमाह वेदनाकर्तुरेव चेत् सुखं वेदयत किं वेदनाकर्तुरेव चेत् सुखं परस्य सुखं वेदयत। वेदनाकर्तुरेव चेत् इति उक्तं खलु व्याख्यायां चेदिति। तत्र पूर्णविरामः स्थापनीयः इति मम भाति। यतः सुखं वेदयते इति तु उदाहरणविषये चर्चां कुर्वन् अस्ति व्याख्या। सुखं वेदयते सुखायते कोऽर्थः नाम जानाति इत्यर्थः इति। एवं खलु। अपि च वेदयते इत्येतस्मिन् विषये व्याख्याता कथयति वा विदचेतनायाम् इति चुरादौ इति कथयति। समीचीनम्। तर्हि सुखादिगणे के शब्दाः सन्ति इति एकवारम् अयं गणः द्रष्टव्यः खलु। अत्र सुख दुःख तृप्त कृच्छ्र अस्र आस्र अलोक प्रतीप करुण कृपण सो एते शब्दाः अस्मिन् गणे दृश्यन्ते क्वचित् धातुपाठे। धातुपाठस्य पाठभेदे जातुचित् शब्देषु भेदः अपि भवितुमर्हति। तदर्थं विभिन्नाः धातुपाठाः एव द्रष्टव्याः स्युः। भवतु। तर्हि सुखं वेदयते सुखायते इति रूपं साधनीयं वर्तते। नाम सुखं जानाति यः सः सुखायते इति उच्यते। तस्य कृते वदामः सुखायते नाम अयं सुखं जानाति इति भावः। रूपाणि वदामः तत्र लटि। सुखायते सुखायेते सुखायन्ते सुखायसे सुखायेथे सुखायध्वे सुखाये सुखायावहे सुखायामहे लिटि। तत्रापि क्रीं लिटि। सुखायां चक्रे सुखायां चक्राते सुखायां चक्रिरे सुखायां चक्रिषे सुखायां चक्राथे सुखायां चक्रिड्वे सुखायां चक्रे सुखायां चक्रिवहे सुखायां चक्रिमहे भूविलिटि। सुखायां बभूव सुखायां बभूवतुः सुखायां बभूवुः सुखायां बभूविथ सुखायां बभूवत्थुः सुखायां बभूव सुखायां बभूव सुखायां बभूविव सुखायां बभूविम असिलिटि। सुखायामासा सुखायामासतुः सुखायामासुः सुखायामासिथ सुखायामासथुः सुखायामासा सुखायामासा सुखायामासिव सुखायामासिम लुटि। सुखायिता सुखायितारौ सुखायितारः सुखायितासे सुखायितासाथे सुखायिताध्वे सुखायिताहे सुखायितास्वहे सुखायितास्महे लृटि। सुखायिष्यते सुखायिष्येते सुखायिष्यन्ते सुखायिष्यसे सुखायिष्येथे सुखायिष्यध्वे सुखायिष्ये सुखायिष्यावहे सुखायिष्यामहे लोटि। सुखायतां सुखायेतां सुखायन्तां सुखायस्व सुखायेथां सुखायध्वं सुखायै सुखायावहै सुखायामहै लङि। असुखायता असुखायेताम् असुखायन्ता असुखायथाः असुखायेथाम् असुखायध्वम् असुखाये असुखायावहि असुखायामहि विधिलिङि। सुखायेत सुखायेयातां सुखायेरन् सुखायेथाः सुखायेयाथां सुखायेध्वम्
सुखायेय सुखाये वहि सुखाये महि आशीर्लिङ्गे सुखायिषीष्ट सुखायिषीयास्तां सुखायिषीरन् अत्रापि तथैव खलु उपसर्गसमानाकारकं पूर्वपदं पृथक् कर्तुं शक्यते खलु सु इति तथैव अस्ति खलु तथा चेत् असुखायत इति न स्यात् लङि स्वखायत स्वखायेतां स्वखायन्त स्वखायथाः स्वखायेथां स्वखायध्वं स्वखायेय स्वखायेवहि स्वखायेमहि विधिलिङ्गे उक्तानि आशीर्लिङ्गे तर्हि तथैव स्यात् स्वखायिषीष्ट स्वखायिषीयास्तां स्वखायिषीरन् स्वखायिषीष्ठाः स्वखायिषीयास्तां स्वखायिषीढ्वं स्वखायिषीय स्वखायिषी वहि स्वखायिषीमहि यदि तु तत्र अस्य अव्युत्पन्नप्रातिपदिकत्वं स्यात् तर्हि तु कदाचित् सः विषयः न प्रवर्तेत नाम उपसर्गसमानाकारकं पूर्वपदं पृथक् कर्तव्यमिति परन्तु द्रष्टव्यं तद्विषये इतोपि चिन्तनीयम् अस्तु नैव आशीर्लिङ्गः आदौ रूपाणि वक्तव्यानि खलु सुखायिषीष्ट सुखायिषीयास्तां सुखायिषीरन् सुखायिषीष्ठाः सुखायिषीयास्तां सुखायिषीढ्वं सुखायिषीय सुखायिषी वहि सुखायिषीमहि तदनन्तरं लुङि स्वखायिष्ट स्वखायिषातां स्वखायिषत स्वखायिष्ठाः स्वखायिषातां स्वखायिढ्वं स्वखायिषी स्वखायिष्वहि स्वखायिष्महि ततः लृङि स्वखायिष्यत स्वखायिष्येतां स्वखायिष्यन्त स्वखायिष्यथाः स्वखायिष्येतां स्वखायिष्यध्वं स्वखायिष्ये स्वखायिष्यावहि स्वखायिष्यामहि इति इमानि रूपाणि अत्र भवेयुः समीचीनं मूले उच्यते कर्तृग्रहणं किं परस्य सुखं वेदयते इत्यत्र व्याख्याता कथयन्नस्ति वा इति सुखं वेदयते इति जानाति इत्यर्थः विधिचेतनायाम् इति चुरादौ नाम अत्र सुखं यद् वर्तते तद् कर्तुः सुखं नास्ति अन्यस्य कस्यचित् वर्तते तज्जानाति इति एवं खलु अतः कर्तुः वेदना अत्र नास्ति कर्तुः सुखम् अत्र गम्यमानं नास्ति इति कृत्वा वाक्यमेव परस्य सुखं वेदयते सुखायते इति अत्र वक्तुं नैव शक्यते इति भावः समीचीनम् इति कश्चन विशेषः अस्मिन् सूत्रे भवति इदानीम् अग्रिमं सूत्रं वयं पठामः अग्रिमं सूत्रं भवति एवं नमो वरीवश्चित्रङः क्यच् इति तत्र नमो वरिवश्चित्रङः इति पञ्चमी विभक्तेः एकवचनान्तं भवति समाहारद्वन्द्वः अत्र भवति नमस् वरिवस् चित्रम् एतेषां द्वितीयं पदं क्यच् इति भवति सम्यक् व्याख्याता कथयति नमस् वरिवस् चित्रम् येषां समाहारद्वन्द्वात् पञ्चमी अस्तु आत्मनेपदार्थं चित्रशब्दः ङिन्निर्दिष्टः एवं खलु यतोहि क्यजन्तत्वात् तत्र वस्तुतः निमित्ताभावात् परस्मैपदप्रत्यय एव खलु स्यात् चित्रङः इत्यत्र ङितकरणसामर्थ्यात् तु आत्मनेपदप्रत्ययः भवेत् इत्यर्थं तत्र ङित्करणं कृतमिति व्याख्याता कथयति विशेषः इतोपि यदि अत्र स्यात् अथवा परिष्करणीयम् अत्र किमपि स्यात् अग्रे ज्ञास्यते पठिष्यते अचिरेण व्याख्याता कथयति शब्दवैरकलहाभ्रकरणमेकेभ्यः करणे इत्यतः करणे इत्यनुवर्तते करणं क्रिया सा च पूजापरिचर्याश्चर्यात्मिका विवक्षिता नमसः पूजायां वरिवसः परिचर्यायां चित्रङ आश्चर्यति वार्तिकैः तदाह करणे नाम अत्र अर्थनिर्णये नाम कस्मात् शब्दात् क्यच् प्रत्ययः कस्मिन् अर्थे भविष्यति इत्येतस्मिन् अर्थे इत्येतदर्थं भाष्ये तत्र वार्तिकानि पठितानि सन्ति तानि वार्तिकानि अर्थतः सङ्कलय्य साक्षात् सूत्रार्थे एव तेषां वार्तिकानां सङ्कलनं कृत्वा सूत्रार्थं कथयति तदाह करणे इत्यनुवृत्य करणे इत्यनुवृत्य इति नाम सूत्रार्थादारभ्य एतत् सूत्रगतं विशेषम् अग्रिमं
वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैरुण्णैर्महर्षिभिरहर्दिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च नामधातु तिङन्ते नामधातुप्रकरणस्य अस्माकं क्रमे 14 पाठ एष सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवेभ्यः।